ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अनिमादिविरावृतां मयूकैरगमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। Gitaji, you can start. Sonali followed by Shantaji and then Arvindji. अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहम् इत्येव विभावये भवानीम्। ॐ ऋषिरुवाच। अथ अष्टमोऽध्यायः ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। अथ अष्टमोऽध्यायः ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। Is me? Yes. ॐ ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। ॐ second time? One time is Okay. Shloka number 11. and the chapter is Rakta Bijavada. Tam ninadamup तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तं निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तं निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम्
तन्निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशम् तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारितः देवी सिंहस्तथा काली सरोषैः परिवारिताः परिवारिताः देवी सिंहस्तथा काली सरोषैः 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 परिवारिताः तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तं निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तं निनादम् उपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तन्निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तन्निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः The previous shloka, it was said, Devi Nanada Vishanaihi Inadaihi Devi Kali Jikhe. She overwhelmed the armies of the Daitya by her sound. Now, Tam Ninadam Devyaha Ninadam Nadam Upashrutya, having heard Shrutva Daitya Sainyaihi Chaturdisham on four directions. On four directions, Devi, Simha, Tata, Kali, Devi, Kali, then Sips. The Simha line also. Saroshaihi, with angrily Parivaritaha, by the armies of the Daitya, Rakshasas, Asura. Then shloka number 12. Etasminnantare भूप विनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम्
एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः भवायामरसिंहानामतिवीर्यबलान्विताः भवायामरसिंहानाम् अतिवीर्यबलान्विताः भवायामरसिंहानाम् अतिवीर्यबलान्विताः भवायामरसिंहानामतिवीर्यबलान्विताः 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 एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुगविष्णूनाम् तथेन्द्रस्य च शक्तयः ब्रह्मेश गुगविष्णूनाम् तथेन्द्रस्य च शक्तयः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम् ययुः
शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः So these two shlokas together can say the meaning. Bhupa is Sambodhana. So Bhupa is, oh Bhupa, oh king. It means this Rishi Ruvacha, the Rishi is telling the story. So we have to remember that should not forget that Maithas Rishi telling the Devi Mahatma the story to Surata and the king and the Vaishya. So whole king, Bhupa. Vinashaya Suradvisham Bhavaya Vinashaya Suradvisham. Vinashaya Suradvisham Bhavaya Amarasimhanam. Something like Gita. Vinashaya Chadushkratam Paritranaya Sadhunam. Suradvisham. Suradvisham Dvish Dhatu. Dvish who hate Suras. They are Asuras. So Suradvisham means Asuraha. Asurana Vinashaya. And Bhavaya is for the Bhava, for the prosperity, for the welfare of Amarasimhana. Amarasimha is Deva. So Devanam Hitaya, Asurana Vinashaya, Etasminantare by this time, then Brahma, Vishnu, Vishnu Nam, Tata Indrasya, also Indra. From Brahmaji, Brahma Isha, Isha is Lord Shiva. Then Brahma Isha Guha is Subramanya. Then Vishnu, then Indra. The Shaktayaha, the power of them, which are Ati Virya Balan Vitaha, which are extremely Virya, powerful and strong. Then Tesham Sharirebhyaha, from their bodies, Vinishkramya, having come out in that form, entered Chandika. So now, therefore, the same Chandika, by the Shakti of Brahmaji, will be Brahmani. So Guha is Skanda, the first Skanda, the different Shaktis will manifest. The power of Guha, power of Vishnu, Vaishnavi. So the next shloka is going to tell that, all those. Ishvara, Ishvari, Maheshwari. So Vishnu Shakti, Vaishnavi. So like that, in Varahi, etc. And Indra, Aindri, Aindrani, Indrani, Indrasya Shakti. So that going to manifest through the body of Chandika. So next shloka 14, where it is, you can see. Sharanji, we didn't chant both the lines together of the previous shlok. 13th, okay. ब्रह्मेश गुगविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः. ययुः means gata, went. Shaktayah agachan, entered the Chandika. Entered Chandika. Okay, please chant. ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः
शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य चण्डिकां ययुः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः Chandikai ब्रह्मेश Yayuhu also you can tell, nothing wrong. Correct only what you said first time. Okay. ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् यस्य देवस्य यद्रूपं यथा भूषणवाहनम् यस्य देवस्य यद्रूपं यथा भूषणवाहनं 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 यस्य देवस्य यद्रूपं यथा भूषणवाहनम् यस्य देवस्य यद्रूपं यथा भूषणवाहनं यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ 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 यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं यद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं यत्तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथा भूषणवाहनं
तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ Yasya devasya yat rupam, the form, and bhushana, the ornaments and the vehicles, tad vadeva, in that same form of the devas who entered into Chandika, they fought with the asuras. That Shakti emerged from the body of Chandika and fought with the asuras. Yodhum ayayo. Ayayo, they came to fight. Then next sloka. Brahma Shakti is Brahmani, that is said here. Amsayukta Vimhanagre Saksha Sutra Kamandaluhu. Amsayukta Vimhanagre Saksha Sutra Kamandaluhu. हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः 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 आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते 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 हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः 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 आयता ब्रह्मणः आयाता आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः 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 आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते So devasya swarupam bhushanam vahanam. Here it is Brahmaji's swarup. Vahanam is Hamsa Yukta Vimanagre Vimanam, the chariot, which is Yukta
yoked with Hamsa. That is the Vahanam of Brahmaji. And Saksha Sutra, Aksha is bead. Akshena Sakavartate. Rudraksha, you say, right? Saksha Sutra is that Japamala. Then Kamandalu. These are the ornaments of Brahmaji. Then Brahmanaha Shakti, Ayata. Ayata came. Ya to go, Aya to come, Ayata, Brahmanaha Shakti. That Shakti which emerged from Chandika is called Brahmani. Maheshwari Vrisharudha Trishula Varadharini. Maheshwari Vrisharudha Trishula Varadharini. माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहेश्वरी वृषारूढा त्रिशूलभरधारिणी माहेश्वरी वृषारूढा त्रिशूलभरधारिणी माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा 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 माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा माहेश्वरी वृषारूढा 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 त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा. There's a part of Veda also. Trishula Varadharini, Trishula Dharini also. Okay, Maheshwari, the Shakti of Maheshwara. Vrisharuda, that Vahana is Vrishabha. Aruda climbed upon the Vrisha, the Vrishabha. Trishula Varadharini. Trishula is Trishula, the best of Trishula, the great Trishula. Holding, that is a weapon. And Mahahivalaya, Valaya is bangle only.
And the bangle is ahi, snakes. Ahihi, agi, ahayaha, it is ikaranta shabda, ahi. And they are maha, it is great. That is a bangle of Lord Shiva, and that is, he has given that to Devi Chandika. Then Chandra Rekha, that crescent moon, what Shiva has, that's ornament. That also Devi Prapta from the Lord Shiva. Therefore, she is called Maheshwari, Maheshwarasya Shakti, Maheshwari. Then from Guha, that is Kaumara, comes Kaumari. Kaumari Shakti Hasta cha Mayuravarvahana. Kaumari Shakti Hasta cha Mayuravarvahana. कौमारी शक्तिहस्ता च मयूरवरवाहना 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 योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ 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 दैत्यानम्बिका गुहरूपिणी So Kumarasya iyam Kaumari Shakti, the power of Guha Kartikeya, and that the Devi who has received all the Shakti manifested through Devi of in the form of the Kartikeya, that is Kaumari, and she is Shakti Hasta. As Kumara has got Shakti, Shakti is the veil, what do you call javelin? Yes, in his hand. That is her weapon. That is the weapon.
And Mayura Vara, Vahanam is Mayura. Mayura Vara, Vara is best, the best, the peacock. And Guharupini in the form of Guharupini, Ambika in the form of the Kartikeya. So, feminine manifestation of Kartikeya, that is Guharupini, that is Kaumari, seated on a peacock, having the Shakti, that weapon in her hand. Daityan Yodhum Abhyayayo. She also to fight with the Devas appeared Abhyayayo. Then Vishnu Shakti Vaishnavi, that is next shloka 18. Tathaiva Vaishnavi Shaktir Garudo Parisamsthita. Tathaiva Vaishnavi Shaktir Garudo Parisamsthita. तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपर संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपर संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ शङ्ख चक्रगदार्शार्ङ्ग खड्गहस्ताभ्युपाययौ शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ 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 तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ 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 तथा एव similarly the Shakti of Vishnu manifested in the form of Vaishnavi. And the Vaganam is Garuda. So Garudopari, Garudasya Upari, Samsita, seated on the Garuda Vaganam.
when with all the weapons, Shankha, Chakra, Gada, Sharanga, Khadga, Hasta. Shankha is conch, Chakra, Chakram, that disc. Gada, Gada is the club. Sharanga, Sharanga is the bow. Chapaha, Khadga, sword. Asta, Asta means the one who has in these in her hand. Sa Abhyupayayo. Yayo is the, therefore don't think it is Prathama Bhakti Dvivacham. It is Kriyapadam. Yayo is singular. Yayo, Yayatuhu, Yayuhu. Yayuhu is Bhagavachanam, remote past, it is Litlakara. So Abhyupayayo means she manifested, came, appeared. The next one is Varaha becomes Varahi. Next one. Yajnavarahamatulam rupam ya bhrato hare. Yajnavarahamatulam rupam ya bhrato hare. यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः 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 शक्ति साप्याययो तत्र वाराहीं बिभ्रती तनुम् शक्ति साप्याययो तत्र वाराहीं बिभ्रती तनुम् शक्तिः साप्याययो तत्र वाराहिं बिभ्रतीतनुम् शक्तिः साप्याययो तत्र वाराहिं बिभ्रतीतनुम् शक्तिः साप्याययो तत्र वाराहीं बिभ्रती तनुम् शक्तिः साप्याययो तत्र वाराहीं बिभ्रती तनुम् शक्तिश्चाप्याययौ तत्र वाराहिं बिभ्रती तनुम् शक्तिः साप्याययौ तत्र वाराहिं बिभ्रतीं तनुम् शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययो तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययो तत्र वाराहीं बिभ्रतीतनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययो तत्र वाराहीं बिभ्रतीतनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम्
यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रती तनुम् So ya Shakti Arehe of the Lord Hari, Bibrataha, not Vivitaha. Here Bibrataha means adorning, wearing, Bridhatu. So Bibrataha, assuming the Vishnu's, the Lord Vishnu Shakti, she became Varahi and having the form, because said Rupam, Bhushanam, Vahanam, all these of the Devas are they entered Devi and manifested in those respective forms. So here Rupam is Varaha Rupam, Yajna Varaha Rupam. That it's not an ordinary Varaha, Yajna Varaha. So that Varaha Murti is visualized as Yajna. As Yajna, so there is some description of is the Yajna Varaha. The whole boar is visualized as a Yajna. So Yajna Varaha. So Yajna means Yajna for that basis is Vedas. So boar has got 4 legs, upper 4 Vedas. So like that some Rupakam is there. So therefore the Yajna Varaha is a form, in that form she appeared, and our Shakti, that Shakti of that Ari is this Varahi, and that Varahi appeared, that Tanum is, form is boar only, assuming the form of a boar, Bibrati, assuming Tatra Ayayo, Tatra Kutra, this Yuddha Kshetre, Ayayo, Apyayayo, she also came. The next one. Narasimhi Nrsimhasya Bibrati Sadrisham Vapuhu. Narasimhi Nrsimhasya Bibrati Sadrisham Vapuhu. नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः नृसिंहस्य बिभ्रति सदृशं वपुः नारसिंही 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 नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः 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 प्राप्ता तत्र सटाक्षेप क्षिप्त नक्षत्रसंहतिः प्राप्ता तत्र सटाक्षेप निक्षिप्त नक्षत्रसंहतिः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः
नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप निक्षिप्तनक्षत्रसंहतिः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप क्षिप्तनक्षत्रसंहतिः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः So Narasimhasya Shaktihi Narasimhi. Narasimhi, it's not Pratyangara. Pratyangara Devi is different, I think. Maybe the same, I don't know. Pratyangara Devi, because she's also of the form of Narasimha only. But anyway, but there's a Pratyangara Suktam in Atharvana Veda. Anyway, it's a powerful Suktam, Pratyangara Devi. Those who do Pratyangara Upasana, they have to, give up their personal comfort, and they will work only for the welfare of others. That is how their things will happen. They say. They generally say, but I don't know. This is I heard like this. That is about Pratyangara Upasana. It's not easy also. So here in Narasimhi. So the Shakti There's a of Narasimha. Pratyangara temple here. Here in Chennai also it is Pratyangara. I've been there many times. Om Dim Ksham Pakshajvala Jagve Karadam Che Pratyangare Ksham Hri Hum Pat Swaha. The mantra like that. Pratyangara mantra. That's very powerful upasana, but it's not everybody can do also. Okay, the yantram and everything is that they worship here in the Chennai temple is a beautiful temple, nice temple. All the tantric, all the murtis are there. Karagi also, very famous. I have seen they bring some people who are possessed or something. They can't stand in front of the Devi. They shout. They want to get away from the temple. I've seen. Anyway, those inexplicable. So Narasimhasya Shakti Narasimhi Bibrati, having assumed Vapuho, the Sharir, the form, so similar to that. Then Prapta Tatra, by the Prapta Tatra Prapta Kutra Yuddha Kshetre Prapta, she came, and Bibrati assuming the body of Narasimha, and Satakshepa Shipta Nakshatra Samhatihi. So the word qualifies, it's a Bahuri Samasa. Sata is the hair, the mane of the manes of the lion. Mane, not manes, mane. Akshepa, Sata, Akshepa, Kshipta, Nakshatra, Samhati. All these words are put together, compound. So Akshepa is shaking the mane. Then by that, Nakshatra, all the Nakshatra, the constellations were just, scattered. The Samhati, the assemblage, just by shaking, she scattered even all the constellation stars. Shaking that she came, Tatra Prapta, Yuddha Bhumim Prapta. I think we'll stop here. Sharanji, I have a question. When we refer to the god, do we say Narasimha or Narasimha? Narasimha is
is there. Narasimha also is there. Both shabdas are different. Nru Shabda, Narasimha. Nara is another Shabda. Nru also human being, Nara also human being. So both Nru Shabda, therefore Nru means human being, Nara also means human being. So Narasimha, Narasimha, both are fine. Both are correct. Okay. Thank you. So it's a compound. So is it referring to a Nara or a Simha? Narasimha. So it is Naraha Simhaha Iva. That way we can interpret, but that meaning we cannot take for, I think, here. Or Narascha Aso Simhascha, that is also possible. He is a man and is a lion also. So in just taking the word, I'm just trying to interpret. That is Karmadarya Samasa. Narascha Aso Simhascha. That is Shabda, Nuru Shabda is there. So therefore Nuru also, Nrsimha also, it is fine. Okay, but Nrsimha as a goddess, I have to check what compound it would be. Naraha Simhaha Iva. Oh, no. We have to do some on this because it's referring to the god. So we have to probe into the compound a little more. Anyway, that compound aside. So both words are there. Narasimha also is there. Narasimha also is there. Nara is Akarantaha Narashabdaha. And Nru is Rikarantaha Nrushabdaha. That also is there. Nru. So if I remember that Nru, once upon a time I taught all this. Nru, Na, Naro, Naraha. That is what declension is. Nara Shabda is like Rama Shabda. Naraha, Naro, Naraha. Nru Shabda is Na, Naro, Naraha. Na means human being. Singular. Prathama Bhakti Eka Vachanam. So in a compound, you have to take the Pratipadikam. So Pratipadikam of Na is Nru and Simha. Together joined become a compound Nasimha. Or Nara plus Simha, compound Narasimha. So both are correct. Okay, we will stop here. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. ಧನ್ಯವಾದ ಧನ್ಯವಾದ ಶರಣ್ಜಿ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದಾः.